नमस्ते यतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे। শব্দ শোনা যাচ্ছে? হ্যাঁ স্যার, শোনা যাচ্ছে। আরে শোনা যাচ্ছে। তিনজন এসেছো তাই তো? আরো দুজন আসার কথা। अच्छा, नमः संस्कृताय मध्यस्तरीय संस्कृत संभाषण वर्गे भवतां सर्वेषां स्वागतम्। संस्कृतम् अतीव सरला भाषा अस्ति। यः कोऽपि जनः किञ्चित् प्रयत्नं करोति चेत् अनायासेन संस्कृतं वक्तुं शक्नोति। अस्माकम् अयं वर्गः अस्ति मध्यस्तरीय संस्कृत संभाषण वर्गः। अस्मिन् वर्गे वयं सर्वे संस्कृतेन संभाषणं कुर्मः। किञ्चित् लघु लघु वाक्यं वदामः। लघु लघु वाक्यं वक्तुं चेष्टां कुर्मः। प्रमादः भवति चेत् अपि वयं सर्वे संस्कृतं किञ्चित् वक्तुं चेष्टां कुर्मः। अत्र ये सन्ति नाम भवन्तः इतः पूर्वं प्राथमिकस्तरं सर्वे पठितवन्तः। प्राथमिकसम्भाषणवर्गं के कृतवन्तः एकवारं वदति वा? प्रिलिमिनरी संस्कृत कोर्स के करेछो? अहं देविका चैटर्जी, अहं कृतवती। भवती कृतवती। अन्यः कोऽपि? अहं तुहिन चक्रवर्ती, अहं कृतवान्। भवान् कृतवान्। अन्यः कोऽपि? अस्मि, अहमपि कृतवती। भवती अपि कृतवती। अपरः कोऽपि? अपरः कोऽपि? दीपान्विता न कृतवती। श्रेया महोदये, भवती न कृतवती? न कृतवती। दीपान्विता भगिनी, भवती कृतवती? न श्रूयते? श्रूयते। श्रूयते। वदतु, भवती कृतवती वा? किं कृतवती? আপনি কি প্রিলিমিনারি সংস্কৃত কোর্সটা করেছেন? না, না कृतवती। शोभनम्। न कृतवती। भवन्तः मां द्रष्टुं शक्नुवन्ति? मम शब्दः श्रूयते? आम् महोदय। स्पष्टमस्ति? स्पष्टमस्ति? क्लेशः नास्ति? क्लेशः नास्ति? वदतु।
अस्ति वा नास्ति वा क्लेशः नास्ति शोभनम् क्लेशनाम अर्थं किम्? क्लेश नाम कष्टं कष्टं नास्ति। नास्ति। अस्तु, भवन्तः ये प्राथमिक सम्भाषणवर्गं कृतवन्तः तेषु कश्चित् एकः वदतु तस्मिन् सम्भाषणवर्गे भवन्तः किं किं ज्ञातवन्तः। कश्चित् एकः वदतु। প্রাথমিক সম্ভাষণ বর্গে আপনারা কি কি পড়েছেন? মানে আমি ব্যাকরণগত দিক, ব্যাকরণ বা এ দিক যাচ্ছি না, সম্ভাষণে তোমরা কি কি শিখেছো? অর্থাৎ अस्माकं कृष्णप्रिया भगिनी दैनन्दिन जीवने बहवः नूतन शब्दं शिक्षां करोमि। नूतन शब्दान् भवन्तः ज्ञातवन्तः दैनन्दिन जीवने। वस्तूनि नामानि शिक्षां करोमि। अस्तु, अन्यत् किमपि? किञ्चित् सर्वनाम शब्दानि शिक्षां करोमि। इदं वस्तु जानाति? दर्वी। सम्यक्। दैनन्दिनजीवने व्यवह्रियते? आम्, दैनन्दिनजीवने इदं वस्तु जानाति? समदर्वी व्यवहारं करोमि। दर्व्याः अन्यः कोऽपि जानाति अस्य वस्तुनः नाम किम्? कोऽपि जानाति? अन्यः कश्चित् वदतु। देविका भगिनी भवती न, अन्यः कोऽपि? तुहिनः, भवान् जानाति इदं वस्तु? समदर्वी। सुपर्णा भगिनी भवती इदं वस्तु जानाति? न जानामि महोदय। सुपर्णा भगिनी न जानामि महोदय। न जानाति। अन्यः कोऽपि? अग्निशलाका किम्? शलाका न, एतदस्ति अग्निपेटिका। अस्य अन्तः यद् वस्तु अस्ति तस्य नाम अस्ति अग्निशलाका। अग्निपेटिका मध्ये अग्निशलाका अस्ति। अग्निपेटिका मध्ये अग्निशलाका अस्ति। इतोपि संस्कृत सम्भाषणं कर्तुं भवन्तः यदा प्रथमम् आगच्छन्ति, प्रथमं भवन्तः किं शिक्षन्ति? भवान् यदि देविका भगिनी तुहिन महोदयं न जानाति तर्हि देविका भगिनी यदा प्रथमं तुहिनेन सह मिलति, अर्थात् मार्गः अस्ति, पन्थाः अस्ति। मार्गः जानाति? रोड। मार्गः अस्ति, देविका गच्छति, तुहिनः आगच्छति। देविका गच्छति, तुहिनः आगच्छति, तदानीं पश्यति। तर्हि भवती आदौ अथवा चिन्तयन्तु, भवताम् इदानीं विश्वविद्यालयः एकः अस्ति। देविका महोदया अपि स्नातकं पठति, तुहिनः अपि स्नातकं पठति। तत्र
देविका अपि गतवती, तुहिना अपि गतवती। देविका तत्र नूतना अस्ति, तुहिनः तत्र नूतनः अस्ति। तर्हि यदा परिचयः भवति, आदौ किं भवति? परिचयः भवति न वा? किं भवति? परिचयः आदौ किं भवति? परिचयः न वा? दीपान्विता भगिनी भवती अवगच्छति? संस्कृतम् अवगच्छति खलु? यदि क्लेशः भवति तर्हि मां वदतु, महोदय अस्य अर्थः कः, अहं न जानामि। यदि क्लेशः भवति तर्हि मां वदतु, महोदय अत्र मम क्लेशः अस्ति, अहं न जानामि, अहं वदिष्यामि। अवगतम्? आम् महोदय। श्रेया भगिनी भवती अपि अवगच्छति? आम् महोदय। सम्यक्। तर्हि अद्य अस्मिन् वर्गे नाम अहं यत्र आसम्, तर्हि आदौ किं भवति? सर्वे आत्मनः परिचयं ददाति, स्वस्य परिचयं ददाति। अद्य अस्मिन् वर्गे अहं नूतनः अस्मि, अहं कानपि न जानामि, कानपि अहं न जानामि, केनापि सह मम परिचयः नास्ति। तर्हि भवन्तः अद्य किं करिष्यन्ति? स्वपरिचयं कारयिष्यन्ति, स्वपरिचयं दास्यन्ति। स्वपरिचये किं किं वक्तव्यं? मम अहं वदामि, भवन्तः एकवारं शृण्वन्तु, तदनन्तरं भवन्तः वदन्तु। अहं वदामि, मम नाम अमितः, मम नाम अमितः, मम ग्रामस्य नाम वासुदेवपुरम्, मम ग्रामस्य नाम वासुदेवपुरम्, मम मण्डलस्य नाम मेदिनीपुरम्, मम मण्डलस्य नाम मेदिनीपुरम्। मण्डलं नाम किम्? जिला। जिला, डिस्ट्रिक्ट। मम मण्डलस्य नाम मेदिनीपुरम्, मम नाम अमितः, मम ग्रामस्य नाम वासुदेवपुरम्, मम मण्डलस्य नाम मेदिनीपुरम्, मम विश्वविद्यालयस्य नाम रामकृष्ण मिशन विवेकानंद शैक्षणिक शोध संस्थानम्, रामकृष्ण मिशन विवेकानंद शैक्षणिक शोध संस्थानम्। मम विश्वविद्यालयस्य नाम रामकृष्ण मिशन विवेकानंद शैक्षणिक शोध संस्थानम्। अहं विद्यावारिधिं करोमि, अहं विद्यावारिधिं करोमि, नाम अहम् इदानीं PhD करोमि। PhD इत्यस्य संस्कृतं किमस्ति? विद्यावारिधिः, विद्यावारिधिः। अवगतवन्तः? स्वपरिचये किं किं वक्तव्यं? मम नाम, मम ग्रामस्य नाम, मम मण्डलस्य नाम, मम विश्वविद्यालयस्य नाम, अहम् इदानीं किं करोमि, तस्य परिचयः एकैकः वदतु। अंकिता भगिनी, भवती मम शब्दं शृणोति? आम् महोदय। शृणोति। भवती अपि प्राथमिकस्तरं पठितवती?
प्राथमिकसंस्कृतसम्भाषणं न पठितवती। अस्तु, निजपरिचयं किञ्चित् कारयतु। मम नाम अंकिता घोषः। मम मण्डलस्य नाम उत्तर 24 परगनाः। परगणाः न भवति, परगनाः। उत्तर 24 परगना, परगणा, केवलं परगणा। परगना। अहं दमदम कैंटोनमेंट नामक स्थाने सुभाषनगर बाइलिन इत्यस्य स्थाने वसामि। इत्यस्मिन् स्थाने वसामि। अस्तु। अहं संस्कृत विद्यालयस्य छात्री अस्मि। छात्रा अस्मि, छात्री न भवति, छात्रा अस्मि। आम् महोदय। छात्रा अस्मि, छात्री न भवति। छात्री, छात्रस्य स्त्री भवति छात्री, अवगतवती? अत्र छात्री बङ्गभाषायां यत् छात्री उच्यते तस्य छात्रा। वदतु। वदतु। समाप्तं वा? आम् महोदय। साधु। दीपान्विता भगिनी, दीपान्विता भगिनी शृणोति भवती? हरि ओम्। मम नाम दीपान्विता घोषः। न, मम एकः प्रश्नः अस्ति। प्रश्नः भवति, अंकितायाः मण्डलस्य नाम किम्? अंकितायाः मण्डलस्य नाम किम्? उत्तर 24 परगना। उत्तर 24 परगना। अतः सर्वे ध्यानेन शृण्वन्तु। अन्यः किं वदति, यतोहि सः वा स्वपरिचयं ददाति। सा स्वपरिचयं केवलं मम कृते न ददाति, भवतां कृतेति ददाति। अतः भवन्तः अपि ध्यानेन शृण्वन्तु। अवगतम्? अहं मध्ये मध्ये प्रश्नं करिष्यामि। आम्, दीपान्विता भगिनी भवती वदतु। मम नाम दीपान्विता घोषः। उत्तर 24 परगना मण्डलान्तर्गते दक्षिण सुभाषनगरे वसामि। केवलम् अहं वदामि, इदानीं कठिनं वाक्यं मास्तु, यतोहि अहं सम्भाषणे इदानीमपि कठिनं वाक्यं प्रति नागतवान् खलु। अतः अहं यथा मम स्वपरिचयं कारितवान्, मम नाम अमितः, मम ग्रामस्य नाम उक्तवान् अहं, मम मण्डलस्य नाम केवलं तदेव भवतु। वदतु। मम नाम दीपान्विता बोसः, मम ग्रामस्य नाम। वदतु। मम मण्डलस्य नाम उत्तर 24 परगना। अहं दमदम कैंटोनमेंट इत्यस्मिन् स्थाने वसामि। मम विश्वविद्यालयस्य नाम द संस्कृत कॉलेज एवं विश्वविद्यालय। संस्कृत महाविद्यालयः विश्वविद्यालयश्च उभयमपि खलु, कॉलेज एंड यूनिवर्सिटी। भवत्याः विश्वविद्यालयस्य नाम संस्कृत महाविद्यालयः विश्वविद्यालयश्च खलु। भवती इदानीं
भवती इदानीं कस्मिन् वर्गे पठति? स्नातकोत्तर विभाग। स्नातकोत्तर प्रथमवर्षे वा द्वितीयवर्षे वा? प्रथमवर्षे। स्नातकोत्तर प्रथमवर्षे भवती पठति। शोभनम्। पश्यतु, अस्मिन् वर्गे अस्माकम् अधिकं कार्यं किमपि नास्ति। अयं वर्गः अस्ति संस्कृतसम्भाषणवर्गः। सम्भाषणं नाम कि सम्यक् भाषणं, साधु भाषणं, शोभनं भाषणं। अतः अहं कथं संस्कृतेन सम्भाषणं करिष्यामि तस्यैव वर्गः अस्ति अयम्। इतोपि अहं कांश्चन विषयान् वदिष्यामि। भवान् यां कामपि भाषां ज्ञातुम् इच्छति चेत् तत्र 4 विषयाः ज्ञेयाः सन्ति। नाम 4 विषयेषु ध्यानं दातव्यम्। के ते विषयाः? प्रथमः विषयः भवति श्रवणं। भाषायाः किं भवति? श्रवणं। प्रथमं किमस्ति? श्रवणं। श्रवणं। प्रथमं किमस्ति द्युति महोदय? श्रवणं। प्रथमं श्रवणं। प्रथममस्ति श्रवणम्। अस्माकं गृहे लघुबालकः भवति न वा? लघुबालकः भवति, शिशुः भवति खलु? बालिका भवति। शिशुः भाषां कदा वदति? कि आदौ सः अ आ इ इति शिक्षति? कश्चित् एवं पाठयति वा आदौ? अनन्तरं किं सः वदति? आदौ सः भाषां कथयति, तदनन्तरं पठति खलु अ इति। तर्हि सः शिशुः, सः लघुबालकः कथं भाषां जानाति? सः पश्यति कश्चित् ज्येष्ठः, ज्येष्ठः नाम अग्रजः, तस्य अग्रजः, तस्य जनकः, तस्य जननी, तस्य अग्रजा किं वदति, किं वदति सा पश्यति। पश्यति न वा? पश्यति। पश्यतु, भवतः अग्रजः अस्ति। अग्रजः मातरं, जननीं वदति, हे जननी जलं ददातु। तदानीं सः लघु बालकः, शिशुः पश्यति, अग्रजः मातरं जननीं वदति, हे जननी जलं ददातु। तदा माता किमपि वस्तु आनीय अग्रजाय ददाति। अग्रजः तं वस्तु स्वीकरोति, तद्वस्तु स्वीकृत्य अग्रजः किं करोति? जलं पिबति। तर्हि सः शिशुः सर्वं पश्यति। तद् अनन्तरं सः किं करोति? तस्य व्यवहारं करोति। तर्हि कामपि भाषाम् अहं यदि ज्ञातुम् इच्छामि, तर्हि यदि भाषां ज्ञातुम् अस्मासु जिज्ञासा अस्ति, अहं ज्ञातुम् इच्छामि, तर्हि आदौ अहं किं करिष्यामि? तस्याः भाषायाः श्रवणं करिष्यामि। किं करिष्यामि? श्रवणं करिष्यामि। भवन्तः कां भाषां ज्ञातुम् आगतवन्तः? संस्कृतभाषां ज्ञातुम् आगतवन्तः। तर्हि वयं कस्याः भाषायाः श्रवणं करिष्यामः? परन्तु अस्माकं तु मातृभाषा का भाषा? बङ्गभाषा। मातृभाषा का भाषा?
बंगभाषा बङ्गभाषा श्रवणं तु न भवति तर्हि कथं सम्भवति अस्ति उपायः यूट्यूब अस्ति न वा यूट्यूब अस्ति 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 यूट्यूब अस्ति यूट्यूब मध्ये आदौ गत्वा वयं किं पश्यामः हिंदी सॉन्ग पश्यामः न वा हिंदी फिल्म पश्यामः न वा भवत्सु कोऽपि गत्वा संस्कृत संभाषणं पश्यति वा पश्यति वा न पश्यति खलु शते कश्चित् एकः पश्यति 100 मध्ये एकजन हयतो देखे ताई ना तर्हि तन्न भवति यदि अहं संस्कृतं किञ्चित् वक्तुम् इच्छामि तर्हि अहं तत्र किं करिष्यामि संस्कृतेन आदौ सम्भाषणं कर्तुं संस्कृतस्य श्रवणं करिष्यामि यूट्यूब गच्छतु यूट्यूब मध्ये सर्च कुर्वन्तु अन्वेषणं कुर्वन्तु संस्कृत कथा संस्कृत गल्पो किमपि लिखतु तत्र आगच्छति तस्य श्रवणं करोतु किं वदति भवन्तः तत्र भाषां न जानीयुः भवन्तः तत्र भाषां न जानीयुः अर्थः अपि न जानीयुः परन्तु तस्य श्रवणं करोतु एकः शिशुः स किम् आदौ सर्वं जानाति वा शनैः शनैः जानाति न वा धीरे धीरे जाने तो एक शिशु से যখন ভাষা শেখে সে কি একসঙ্গে 100টা ভাষা শিখে নেয় নাকি 100টা শব্দ সে শিখে নাই কি न जानाति शनैः शनैः सह जानाति न वा आं महोदय शनैः शनैः जानाति खलु तथैव वयमपि किं कुर्मः संस्कृतं श्रोष्यामः यत्र अस्माकं क्लेशः अस्ति अहम् अस्य शब्दस्य अर्थं न जानामि अहं किं करिष्यामि तस्य शब्दस्य लेखनं मम पुस्तिकायां करिष्यामि अवगतं तुहिनः भवान् शृणोति पुनः एकवारं वदतु महोदय यदि कश्चित् नूतनः शब्दः आगच्छति तर्हि अहं तस्य नूतनस्य शब्दस्य लेखनं करिष्यामि अस्माकं हस्तेन लिखिष्यामि मम पुस्तिका अस्ति खलु अभ्यास पुस्तिका खाता एक्सरसाइज बुक भवति न वा आम् आम् तस्यां पुस्तिकायां लिखिष्यामि अनन्तरम् अहं प्रक्ष्यामि महोदय अस्य शब्दस्य अर्थः कः अवगतवती भवन्तः अवगतवन्तः आं महोदय तर्हि आदौ किं करिष्यामि संस्कृतस्य श्रवणं करिष्यामि तद् अनन्तरम् अहं किं करिष्यामि लेखनं करिष्यामि किं करिष्यामि लेखनं परम् आगच्छतु तदनन्तरम् अहं पठनं करिष्यामि संस्कृतस्य किं करिष्यामि पठनं करिष्यामि मम पार्श्वे यदि किञ्चित् पुस्तकमस्ति तर्हि अहं तस्य पुस्तकस्य किञ्चित् पठनं करिष्यामि किं करिष्यामि पठनं करिष्यामि अहम् अर्थं न जानामि अस्य कः अर्थः इति अहं न जानामि परन्तु तथापि अहं तं ग्रन्थं पठिष्यामि तदानीं किं भविष्यति कश्चित् नूतनः शब्दः आगच्छति तस्यापि अहं पुस्तिकायां लेखिष्यामि अवगतवन्तः अहं किं वदामि आं महोदय तर्हि
पुस्तिकायां लेखिष्यामि। यतोहि अहं न पठामि चेत् तद् बुद्धौ नागमिष्यति न वा? बुद्धौ आगच्छति चेत् अहं यदा सम्भाषणं करिष्यामि तदानीं तत् स्फुरति आगच्छति। भवान् यदि ग्रन्थं पठति अनन्तरं किं गच्छति अस्माकं कृते शब्दानाम् एकः आवलिः आगच्छति। अस्माकं शब्दानां कर्तुम् इच्छामि। वदतु अहं संस्कृतं किञ्चित् ज्ञातुम् इच्छामि। अहं সংস্কৃতম কিঞ্চিত জ্ঞাতুম ইচ্ছামি। স্যার এটা কি হবে যে মেয়েকে বড় করার পাশাপাশি এইটা করার চেষ্টা করছি, যে পাশাপাশি বলি সাথে সাথে। কন্যাম সেখানে একটা হয় সত্রী প্রত্যয় হয়, সত্রী প্রত্যয় হয়তো তোমরা পড়েছো। কন্যাম পালয়ন্তি অহম সংস্কৃতম জ্ঞাতুম ইচ্ছামি, মানে কন্যাকে পালন করার সাথে সাথে আমি সংস্কৃত পড়তে চাইছি। কন্যাম
पालयन्तीं संस्कृतं अहं पालयन्ती संस्कृतमपि ज्ञातुम् कन्यां पालयन्ती अहं संस्कृतं ज्ञातुम् इच्छामि। इच्छामि। इदानीं देविका भगिनी भवती इदानीं गृहकर्त्री अस्ति खलु, हौस् वैफ्, गृहकर्त्री नाम न पठति इदानीं। न पठामि। अस्तु, तर्हि भवती संस्कृतं ज्ञातुं नाम पूर्वं पठितवती, इदानीं भवती जननी अस्ति, स्वकन्यां पालयन्ती, भवती संस्कृतं ज्ञातुम् इच्छति खलु? आम्। शोभनम्। अधुना द्युति भगिनी। मम नाम द्युति दत्ता अस्ति। मम नाम न भवति, मम नाम द्युति दत्ता अस्ति। मम मण्डलस्य द्युतिः दत्ता अस्ति। मम मण्डलस्य नाम कलिकाता अस्ति। मम विश्वविद्यालयस्य नाम स्कॉटिश चर्च कॉलेज अस्ति। अनन्तरं किं वदामि? भवत्याः ग्रामस्य नाम अथवा नगरस्य नाम? मम नगरस्य नाम अपि कलिकाता अस्ति। नगरस्य नाम अपि कलिकाता। भवती इदानीं कस्यां कक्षायां पठति? एकं वर्षे पठामि। विश्वविद्यालयस्य एकं वर्षे पठामि। विश्वविद्यालयस्य एकं ग्रन्थं पठति? एकं वर्षे। प्रथमवर्षे स्नातक प्रथमवर्षे खलु? आं महोदय। स्नातक प्रथमवर्षे उत स्नातकोत्तर प्रथमवर्षे? BA फर्स्ट ईयर अथवा MA फर्स्ट ईयर? BSc। हाँ। अस्तु, स्नातक प्रथमवर्षे अहं स्नातक प्रथमवर्षे पठामि। बहु सम्यक्, शोभनम्। इतः पूर्वं भवती कुतश्चित् संस्कृतं ज्ञातवती वा? কুতশ্চন অর্থ? কোথাও থেকে কি সংস্কৃত পড়েছো? সংস্কৃতस्य प्रिलिमिनरी कोर्स कृतवती भवती? संस्कृतस्य प्राथमिक सम्भाषणवर्गं भवती समापितवती। মানে प्राथमिक सम्भाषण वर्ग তুমি শেষ করেছো खलु? परीक्षामपि उत्तीर्णवती खलु? आम् महोदय। अस्तु, शोभनम्। इदानीम् अस्ति श्रेया भगिनी। महोदय, मम नाम श्रिया घोष अस्ति। मम नगरस्य नाम कलिकता अस्ति। मम मण्डलस्य नाम कलिकता अस्ति। मम प्रतिष्ठानस्य नाम भारतीय सांख्यिकीय प्रतिष्ठान अस्ति। भारतीय सांख्यिकीय स्टैटिस्टिकल संगणकीय। ओ अच्छा, अस्तु अस्तु। नाम किमुच्यते तत्? सांख्यिकीयं
सांख्यकीयम् এটা আচ্ছা আর রিসার্চ কে কি বললেন नाम रिसर्च इति गवेषणा अच्छा रिसर्च पीएचडी वा एमफिल वा पीएचडी विद्यावारिधि अच्छा अहं कलिकता विश्वविद्यालये विद्यावारिधि करोमि अथवा कृतवती अनन्तरं भारतीय सांख्यकीय प्रतिष्ठाने कार्यं करोमि बहु सम्यक् शोभनम् सुपर्णा भगिनी भवती वदतु मम नाम सुपर्णा सेनः अस्ति मम ग्रामस्य नाम रूपदः इति मम मण्डलस्य नाम नदिया इति अहं महात्मा गान्धी केन्द्रीय विश्वविद्यालयतः विद्यावारिधिं करोमि इदानीं संस्कृतविषयस्य उपरि भवत्याः मण्डलस्य नाम किम् नदिया इति नदिया बहु सम्यक् शोभनम् तुहीनः भवान् वदतु स्वपरिचयम् मम नाम तुहीन चक्रवर्ती मम ग्रामस्य नाम दक्षिणकन्नानगरः मम मण्डलस्य नाम दक्षिण चब्बीस परगना मम महाविद्यालयस्य नाम विवेकानंद महाविद्यालय अहं स्नातकोत्तरे तृतीयवर्षे पठामि स्नातकोत्तर द्वितीयवर्षे पठति खलु स्नातकोत्तर द्वितीयवर्षे न महोदय स्नातक द्वितीयवर्षे ओहो तृतीयवर्षे ग्रेजुएशन सेकेंड ईयर थर्ड ईयर तृतीयवर्षे सम्यक् शोभनम् इदानीं किञ्चित् अहम् उपस्थितिं स्वीकरोमि द्युति महोदय अस्ति अंकिता बोस चक्रवर्ती अस्तु तर्हि इदानीं भवन्तः स्वस्य नाम स्वस्य ग्रामस्य नाम मण्डलस्य नाम विश्वविद्यालयस्य नाम पुनः इदानीं भवन्तः किं कुर्वन्ति तद्विषये किञ्चित् उक्तवन्तः खलु उक्तवन्तः खलु आम् महोदय इदानीम् अहं यथा वदामि भवन्तः तथा वदिष्यन्ति अहं किं वदामि भवन्तः किञ्चित् ध्यानेन शृण्वन्तु मम नाम अमितः मम गृहे जनकः अस्ति मम जनकस्य नाम निताई साउ मम
गृहे मम जननी अस्ति। मम गृहे मम जननी अस्ति। मम जनन्याः नाम कल्पना। मम जनन्याः नाम कल्पना। मम गृहे मम अनुजः अस्ति। मम गृहे मम अनुजः अस्ति। मम अनुजस्य नाम सुमितः। मम अनुजस्य नाम सुमितः अस्ति। अवगतवन्तः? अहं किं उक्तवन्तः? मम नाम, मम गृहे जनकः अस्ति, मम जनकस्य नाम, मम गृहे जननी अस्ति, मम जनन्याः नाम, मम गृहे अनुजः अस्ति, मम अनुजस्य नाम। उक्तवान् खलु अहम्? इदानीं भवन्तः भवतां गृहे के सन्ति वदिष्यन्ति। अवगतवन्तः? इदानीम् अन्तिमात् उपरि गमिष्यति। आदौ वदिष्यति तुहिनः। तुहिनः वदतु। महोदय, मम नाम तुहिनः। मम गृहे मम जनकः अस्ति। मम जनकस्य नाम रमेण चक्रवर्ती। मम गृहे मम जननी अस्ति। मम जनन्याः नाम सुनीता। मम गृहे मम पितामही अस्ति। मम पितामह्याः नाम सीखा। शोभनम्। अनन्तरम् अग्रजः अस्ति। अग्रजः अस्ति। तुहिनः अग्रजः अस्ति। नास्ति। अनुजः अस्ति। अनुजः अस्ति। अग्रजः अस्ति। अनुजः नास्ति। अग्रजः अपि नास्ति। अनुजः अस्ति वा? अनुजः अस्ति। अनुजः अपि नास्ति। तर्हि भवतः गृहे जनकः अस्ति, जननी अस्ति, पुनः पितामही अस्ति खलु? आम् महोदय। आम्। भवान् अस्ति। तर्हि चत्वारः सन्ति। चत्वारः सन्ति खलु? आम्। चत्वारः सन्ति। शोभनम्। शोभनम्। श्रेया भगिनी। मम नाम श्रिया अस्ति। मम गृहे मम जनक अस्ति। मम जनकस्य नाम श्री अश्रिताव घोष अस्ति। मम गृहे मम जननी अस्ति। मम जनन्या नाम शर्मिष्ठा अस्ति। शर्मिष्ठा अस्ति। हम शोभनम्। हाँ, वयं तीन जन के बोलबो। गृहे तिस्रः खलु? भवती त्रयः सन्ति। क्षम्यताम्। गृहे भवन्तः त्रयः खलु? गृहे भवन्तः त्रयः सन्ति। त्रयः जनाः न, यदि भवती वदति न, अहं यदा वदामि तदा वदामि भवन्तः त्रयः सन्ति। यदि भवती वदति तर्हि गृहे वयं त्रयः स्मः। वयं त्रयः स्मः। वयं तदपि त्रयः स्मः। अहं
अहम वदामि, किञ्चित् ध्यानेन पश्यन्तु। अस्मि स्मः स्वः तस्य परिचयं किञ्चित् कारयामि। अहम् अस्मि, अहम् अस्मि चेत् निज तमेवं संस्कृते वदतु। अहमस्मि, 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 सर्वे वदन्तु। अहम् मम पार्श्वे अपरः अपि अस्ति। आवाम আমরা দুজন, मैं दो, ठीक है। तो अहम अस्मि, आवाम स्वः, आवाम स्वः, अहम अस्मि, आवाम किम, आवाम स्वः, स्वः, आवाम किम भविष्यति, स्वः, हरि ओम, आवाम स्वः। तर्हि अहम किं भवति, अहम किं भविष्यति, अहम, अहम् अस्मि, अहम, आवाम स्वः, अहम अस्मि, आवाम स्वः, वयं स्मः, वयं स्मः, स्मः, अहम् वयं अस्मि, स्मः, आवाम, आवाम स्वः, वयं स्मः। भवन्तः सर्वे वदन्तु एकवारं। द्युति वदतु। द्युति भगिनी भवती शृणोति? महोदय। वदतु। अहम् अस्मि, अस्मि, वदतु। आवाम स्वः, आवाम स्मः, आवाम स्वः, स्वः अन्ते आवाम स्वः, वदतु। स्मः, वयं स्मः, अहम् अस्मि, आवाम स्वः, वयं स्मः, वयं किं भविष्यति, वयं स्मः। द्युति भगिनी किञ्चित् वदतु भवती। स्वयं वदतु, स्वयं वदतु किञ्चित्। अहम् अस्मि, आवाम स्वः, वयं स्मः, वयं स्मः। द्युति भगिनी भवती एकवारं वदतु पुनः। अहम् अस्मि, आवाम स्मः, वयं स्वः, आवाम स्वः, वयं आवाम स्वः, आवाम स्वः, वयं वयं स्मः, वयं स्मः, वयं स्मः, वयं स्मः। अंकिता भगिनी भवती वदतु। अहम् अस्मि, आवाम स्वः, वयं स्मः, वयं स्मः। तुहीनः भवान् वदतु। आम् महोदय। अहम् अस्मि, आवाम स्वः, वयं स्मः, वयं स्मः। अवगतवन्तः? इदानीम् इतोपि किञ्चित् वदामि, भवन्तः ध्यानेन शृण्वन्तु। अहं खादामि, अहं खादामि, आवाम खादावः, आवाम खाद, अपरः कश्चित् अत्र अस्ति, सोऽपि खादति,
अहं खादामि, एषः अपि खादति। तर्हि अहं खादामि, आवां खादावः, आवां खादावः, वयं वयं खादामः, वयं किं कुर्मः, वयं खादामः। सर्वे वदन्तु, अहं खादामि, आवां खादावः, वयं खादामः, वयं खादामः, वयं खादामः, खादामः, अहं खादामि, आवां खादावः, वयं खादामः। द्युति भगिनी भवती अस्ति? द्युति, हाँ वदतु। खादामि, खादामि, अहं खादामि, वयं आवां आवां खादावः, आवां तू आवां खादावः, আমরা দুজন বলি না। वयं वयं खादामः, वयं खादामः, वयं खादामः। सम्यक्। अहं अहं लिखामि, अहं लिखामि, अहं लिखामि, आवां लिखावः, आवां लिखावः, वयं वयं लिखामः, वयं लिखामः। अहं लिखामि, आवां लिखावः, वयं लिखामः, वयं लिखामः। तुहिनः वदतु। अहं लिखामि, आवां लिखावः, वयं लिखामः। शोभनम्। अहं अहं गच्छामि, अहं गच्छामि, आवां गच्छावः, आवां गच्छावः, वयं वयं गच्छामः, वयं गच्छामः, अहं गच्छामि, आवां गच्छावः, वयं गच्छामः, वयं गच्छामः। अंकिता भगिनी भवती वदतु। अहं गच्छामि, आवां गच्छावः, वयं गच्छामः। अहं गच्छामि, आवां गच्छावः, आवां गच्छामः। दीपान्विता भगिनी, अहं धातु वदामि, भवान् अहं योजयित्वा वदतु। दीपान्विता भगिनी शृणोति भवती? अहं गच्छामि, आवां गच्छावः, वयं गच्छामः। वयं गच्छामः न, अहमिदानीं धातु वदामि, तर्हि किं जातम्? गच्छामः, तर्हि किं जातम्? अस्मि, स्वः, स्मः। लिखामि, लिखावः, लिखामः। गच्छामि, गच्छावः, गच्छामः। जातं खलु? तर्हि पठामि किं भविष्यति? पठामि। सर्वे वदन्तु, सर्वे अनम्यूट् कुर्वन्तु। पठामि, पठावः, पठामि, पठावः, पठामः। पठामि, पठावः, पठामः। गायामि,
गायामि, गायावः, गायामः। गायामि, गायावः, गायामः। हसामि, अहं हसामि। तर्हि हसामि किं विषयः? हसामः हसामि हसामि, हसावः हसावः, हसावः हसामः हसामि। पठामि, पठामि, तुष्टि, हरि ओम्। श्रूयते? मम शब्दः श्रूयते? न श्रूयते स्पष्टं। सम्यक्। स्पष्टं न श्रूयते वा? आं महोदय, ध्वनिः न आगच्छति। नागच्छति, क्लेशः भवति। इदानीं श्रूयते? आम् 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 श्रूयते। स्पष्टं खलु? स्पष्टं, हा स्पष्टं श्रूयामि। तर्हि किं भवति? पठामि, पठामि, वदन्तु सर्वे। पठामि, पठावः, पठामि, पठामः। पठावः पठामः पठामि, पठावः, पठामः। अवगच्छामि, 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 अवगच्छावः अवगच्छामः। अवगच्छामि, अवगच्छावः, अवगच्छामः। तर्हि अहं वदामि। पश्यतु, अहं वदामि। अहं गच्छामि, वयं गच्छामः, वयं गच्छामः। अहं हसामि, आवां हसावः आवां हसामः, आवां हसावः, आवां हसावः। वयं खादामः, वयं खादामः, अहं खादामि। वयं पठामः, अहं पठामि। पठामि। अवगत वा? ज्ञातवन्तः? संस्कृतं सरलं न वा? सरलम्। अतीव सरला भाषा, अतीव सरला भाषा। किञ्चित् ध्यानं ददातु। सम्भाषणं कर्तुं संस्कृते किमपि नास्ति। किञ्चित् प्रयत्नं कुर्वन्तु, सर्वं भवन्तः वदिष्यन्ति। तर्हि अहं कुत्र आसम्? मम परिचये, मम गृहे के सन्ति। तर्हि श्रेया भगिनी, भवती किं वदिष्यति? मम गृहे वयं त्रयः किं भविष्यति? स्मः। वयं त्रयः स्मः। अवगतवती? अस्तु। इदानीं अस्ति दीपान्विता भगिनी। वयं गृहे मम जनकः अस्ति। जननी अपि अस्ति। मम जनन्याः नाम वर्णानि। मम भवत्याः जनकस्य नाम? बापि। बापी। महोदय। सम्यक्, शोभनम्। मम अनन्तरं ज्येष्ठो भ्राता अस्ति। मम ज्येष्ठो भगिनी अस्ति।
ज्येष्ठा भगिनी अस्ति, ज्येष्ठ ज्येष्ठः भ्राता अस्ति, ज्येष्ठा अग्रजः अस्ति खलु, ज्येष्ठः अग्रजः अस्ति, पुनः ज्येष्ठा अग्रजा अपि अस्ति खलु। तर्हि भवत्याः ज्येष्ठ ज्येष्ठः इति अवगम्यते खलु, पुनः अग्रजा वदति चेदेव ज्येष्ठा इति अवगम्यते। যেমন বালক যাচ্ছে, এটার দ্বারা যথা বালকः गच्छति अनेन प्रयोगेन अवगम्यते एकः बालकः गच्छति না বা বালকः गच्छति, এটা যদি আমি বলে দিই তাহলে আমি সেখান থেকে বুঝতে পারি কিনা যে একজনই বালক যাচ্ছে, বুঝতে পারি তো? अवगम्यते। तथैव अग्रजः नाम, अग्रज বলতে কি আমার থেকে সে বড়, তাই না? তাই সেখানে আর জ্যেষ্ঠ বা জ্যেষ্ঠা, अग्रज হলে अग्रजः, বোন হলে বা দিদি হলে अग्रजा। अवगतवन्तः? मम गृहे मम अग्रजः अस्ति, मम अग्रजा अस्ति। मम अग्रजस्य नाम वदतु। मम अग्रजस्य नाम सन्दीपनः। सन्दीपनः, बहु सम्यक्, शोभनम्। अग्रजायाः नाम अंकिता। अंकिता, शोभनम्, साधु। अस्तु, इतोपि कश्चित् इतः परं कः अस्ति? देविका अग्रजे भवतु। आम् महोदय। मम नाम देविका, मम गृहे मम पति अस्ति, मम पत्या नाम शोभन बैनर्जी, मम गृहे मम कन्या अस्ति, पत्युः नाम शोभन बैनर्जी, मम गृहे मम कन्या अस्ति, कन्याया नाम ऐशी बैनर्जी अस्ति। ऐशी बैनर्जी, शोभनम्। न श्रूयते महोदय, श्रोतुं न शक्नोमि। न श्रूयते। इदानीं स्पष्टं न भवति। स्पष्टं न भवति महोदय। नेटवर्क इति समस्या भवति, न श्रूयते।
इदानीं श्रूयते? आं महोदय। महोदय। आं महोदय। कः आसीत्? मम गृहे के सन्ति? गृहे जनकः अस्ति? न, जनक नास्ति। जनकः नास्ति। जनकस्य नाम किम् आसीत्? स्वर्गीय सुखेन्दु चैटर्जी इति अस्ति। आसीत् खलु? सुखेन्दु चैटर्जी इति आसीत्। साधु। मम गृहे इतोपि किमपि इदानीं तत् वस्तु किञ्चित् अहं दर्शयामि। भवन्तः अपि भवतां पार्श्वे किं किम् अस्ति नास्ति किं किम् अस्ति तद् वदिष्यति। मम एतदस्ति मम गृहं। किमस्ति? मम गृहं। मम गृहे लेखनी अस्ति। किमस्ति? वदन्तु किमस्ति? लेखनी अस्ति। मम गृहे मापिका अस्ति। का अस्ति? मापिका अस्ति। मम गृहे तालः अस्ति। किमस्ति? तालः अस्ति। गृहे कुञ्चिका अस्ति। किमस्ति? कुञ्चिका अस्ति। कुञ्चिका। मम गृहे उत्तोलिका अस्ति। किमस्ति? उत्तोलिका अस्ति। महोदय, तालः वा तालः किं भवति? तालः तयाकार ल विसर्गो। तालः। अस्तु। तालः। मम गृहे कूपी अस्ति। किमस्ति? कूपी अग्निपेटिका अस्ति। क्षम्यताम् अग्निपेटिका अस्ति। मम गृहे अग्निपेटिका अस्ति। मम गृहे अग्निशलाका अस्ति। अग्निशलाका अस्ति। मम गृहे दर्पणम् अस्ति। किमस्ति? दर्पणम् अस्ति। मम गृहे कूपी अस्ति। किमस्ति? कूपी अस्ति। मम गृहे तैलम् अस्ति। किमस्ति? तैलम् अस्ति। मम गृहे कङ्कतम् अस्ति। किमस्ति? कङ्कतम् अस्ति। मम गृहे चमसः अस्ति। किमस्ति? चमसः अस्ति। मम गृहे सन्दंशिका अस्ति। किमस्ति? न अवगच्छामि महोदय। महिला सन्दंशिका। महिलाः व्यवहरन्ति न वा? अस्याः व्यवहारं कुर्वन्ति खलु? क्लीप् भवति खलु? सन्दंशिका दन्तेसो दन्तनैद सन्दंशिका तालव्यशय हर्षैकार कयाकार सन्दंशिका दन्तेन दय अनुस्वार तालव्यशय हर्षैकार कयाकार
मम गृहे संदंशिका अस्ति। मम गृहे नखरञ्जनी अस्ति। किमस्ति? नखरञ्जनी अस्ति। नखरञ्जनी अस्ति। नाम किं बङ्गभाषायां? नेल पॉलिश नास्ति आङ्गले। नेल पॉलिश आङ्गले खलु। संस्कृतस्य बङ्गभाषायां किमुच्यते अहं न जानामि। भवन्तः जानन्ति वा? नखरञ्जनी भवति। नखरञ्जनी इत्येव भवति। बहु सम्यक्। तर्हि भवतु। तर्हि मम गृहे नखरञ्जनी अस्ति। मम गृहे नेत्ररञ्जनी अस्ति। ऐसा अस्ति। ओके, काजल लगाए ना? हाँ। नेत्ररञ्जनी किमस्ति? नेत्ररञ्जनी। मम गृहे नेत्ररञ्जनी अस्ति। तर्हि मम गृहे कति वस्तूनि सन्ति न वा? अहम् एकं वस्तु दर्शयामि, भवतः वदतु। किमस्ति? किमस्ति? हरि ओम्, श्रूयते? आं महोदय। हरि ओम्। आं महोदय। किमस्ति? कः वस्तु? नाम किम्? मम गृहे किमस्ति? तालः। मम गृहे किमस्ति? अग्निपेटिका। मम गृहे किमस्ति? लेखनी अस्ति। मम गृहे किमस्ति? नखरञ्जनी अस्ति। मम गृहे किमस्ति? मापिका अस्ति। सर्वे वदन्तु। मम गृहे किमस्ति? कुञ्चिका अस्ति। मम गृहे किमस्ति? पुत्तलिका अस्ति। पुत्तलिका अस्ति। मम गृहे किमस्ति? संदंशिका अस्ति। मम गृहे किमस्ति? चषकः अस्ति। किमस्ति? चषकः। चषकः। मम गृहे किमस्ति? कङ्कतम् अस्ति। कङ्कतम् अस्ति। गृहे किमस्ति? अस्य नाम जानाति? किमुच्यते अस्य संस्कृतं? स्यूतः। एषः भवति स्यूतः। एषः भवति स्यूतः। भवति धनस्यूतः। किमस्ति एषः? धनस्यूतः। अस्मिन् स्यूते धनं भवति न वा? धनम् अत्र भवति वा अत्र भवति वा? अत्र धनस्यूते धनं भवति। धनस्यूते धनं भवति। अतः एषः अस्ति धनस्यूतः। तर्हि मम गृहे किमस्ति? धनस्यूतः। तर्हि एकः पञ्च वाक्यानि वदन्तु। भवतां गृहे किं किम् अस्ति? किं किम् अस्ति? आदौ वदतु। अंकिता भगिनी भवती वदतु। भवत्याः गृहे किं किम् अस्ति? मम गृहे शब्दानि गृहीत्वा वदामि। एतानि शब्दानि गृहीत्वा न अतः इतोपि भवान् यदि किमपि नूतनं शब्दं वक्तुं शक्नोति चेत् वदतु। भवती यदि वक्तुं शक्नोति तर्हि वदतु। चिन्ता नास्ति। अहं मम गृहे किं किम् अस्ति तद् दर्शितवान्। भवन्तः भवतां गृहे किं किम् अस्ति तद् वदतु।
पञ्चवाक्यानि वक्तव्यानि। मम गृहे उत्पीठिका अस्ति, हस्तघटिका अस्ति, दण्डदीपः अस्ति, कूपी अस्ति, स्यूतः अस्ति। कूपी अस्ति, स्यूतः अस्ति। हस्तघटिका हस्तघटिका नाम हैंड वॉश, ताई तो रिस्ट आम् वॉश। महोदय। हस्तघटिका न भवति, घटी अवगतवती? घटी आम् भवति, महोदय। घटी, घटिका न। शोभनं, साधु, उत्तमः प्रयासः। देविका भवती वदतु। मम गृहे शीतकम् अस्ति, मम गृहे कर्तरी शीतकम् अस्ति, मम गृहे कर्तरी अस्ति, कर्तरी अस्ति, शोभनं। मम गृहे व्यजनम् अस्ति, मम गृहे अवकारिका व्यजनम् अस्ति, अवकारिका अस्ति, अवकारिका अस्ति, शोभनं। मम गृहे द्रोणी अस्ति, द्रोणी अस्ति, शोभनं, साधु, उत्तमः। इतोपि कः अस्ति? दीपान्विता भगिनी। पुस्तकम् अस्ति, मम गृहे लेखनी अस्ति, पुस्तकम् अस्ति, मम गृहे अङ्कनी अस्ति, मम गृहे मापिका अस्ति, मम गृहे लेखनी स्यूतः अस्ति। लेखनी स्यूतः अस्ति। अस्तु, शोभनम्। इदानीं प्रयाति। मम गृहे पुस्तकम् अस्ति, मम गृहे लेखनी अस्ति, मम गृहे मापिका अस्ति, मम गृहे दर्पणम् अस्ति, मम गृहे तालः अस्ति, मम गृहे कुञ्चिका अस्ति। तुहिना। आम् महोदय। कुञ्चिका अपि अस्ति। मम गृहे व्यजनमस्ति, मम गृहे तालः अस्ति, मम गृहे कुञ्चिका अस्ति, मम गृहे पुस्तकानि सन्ति, मम गृहे छुरिका अस्ति, मम गृहे कर्तरी अस्ति। अस्तु, शोभनम्, उत्तमः प्रयासः, उत्तमम्। एतत् सर्वं पूर्वं जातं खलु? आम् महोदय। पूर्वं कृष्णप्रिया भगिनी पाठितवती खलु? आम् आम्। एषः सः इत्यपि पाठितवती। महोदय, वदतु श्रेया भगिनी। कर्तरी व्यजनं किम् अर्थम्? कर्तरी व्यजनं नाम व्यजनं नाम कर्तरी नाम छुरिका, छुरी, छुरी, छुरी। अवकारिका? अवकारिका नाम किमुच्यते? तस्य देविका भगिनी, अवकारिका नाम? अवकारिका नाम डस्टबिन्। डस्टबिन्, अस्तु अस्तु, सम्यक्। डस्टबिन्, डस्टबिन्। शीतकं नाम एसी। शीतकं नाम एसी। फ्रिज् न भवति? फ्रिज् अपि भवति, एसी अपि भवति। अस्तु अस्तु। अथवा एसी कृते इतोपि एकः व्यवहारः भवति।
इदानीं नागच्छति। तस्य संस्कृतम् इदानीं नागच्छति। शीतकस्य कृते व्यवहार नाम एसि कृते इतोपि एकः शब्दः अस्ति। शीततापनियन्त्रण यन्त्रं शीततापनियन्त्रण यन्त्रं शीततापयन्त्रं तदपि नाम एवं कृत्वा वक्तुं शक्यते, परन्तु तथापि संस्कृतभारत्याः एकः शब्दः अस्ति, अहम् इदानीं विस्मरामि, बहु सम्यक् शब्दः अस्ति, अहं ज्ञात्वा परस्मिन् वर्गे वदिष्यामि। इदानीं देविका महोदया वदति एकं शब्दः द्रोणी नाम बाल्टी अत्र अस्माकं प्रमादः भवति दर्वी पुनः द्रोणी। दर्वी नाम एतदस्ति दर्वी, एषः अस्य लघुकायः भवति खलु, मूलिका प्रभृति खाद्यते खलु अस्माभिः, तद्भवति चमसः। एषः भवति दर्वी, एषा भवति दर्वी। लघु भवति यत् तास्ति चमसः, सः चमसः, एषा अस्ति दर्वी। अवगतवती? पुनः यत् यस्य रन्धनं भवति तस्य समानं रूपं भवति खलु, अतः तस्य नाम अस्ति समदर्वी। तस्य नाम किमस्ति? समदर्वी। पुनः यस्य नाम तद् जलं यत्र धार्यते, बाकेट बाल्टी जेटाके बोली আমরা বাংলাতে, तस्य संस्कृतमस्ति द्रोणी। अवगतवन्तः? पुनः एकत्र इतोपि एकत्र अस्माकं प्रमादः भवति, तदस्ति किमुच्यते, इदानीमेव चिन्तितवान्। एतद् भवति खलु गृहे, एतद् भवति न वा? अस्याः नाम किम्? वेल्ल्याम्। वेल्लनी, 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 अस्याः नाम अस्ति वेल्लनी, अस्याः नाम अस्ति वेल्लनी। तर्हि अस्याः नाम किम्? कूपी। तर्हि कूपी अस्ति, किमस्ति? कूपी अस्ति। जलं नास्ति। कूपी अस्ति, जलं नास्ति। तालः अस्ति, तालः अस्ति, तालः नास्ति। तालः अस्ति, तालः अस्ति, तालः नास्ति। धनस्यूतः अस्ति, धनस्यूतः अस्ति, धनं नास्ति, धनं नास्ति। तैलम् अस्ति, तैलम् अस्ति, तैलं नास्ति, तैलं नास्ति। अग्निपेटिका अस्ति, अग्निपेटिका अस्ति, अग्निशलाका नास्ति, अग्निशलाका नास्ति।
अग्निशलाका नास्ति वा? नास्ति अस्ति? नास्ति अग्निपेटिका अस्ति, अग्निशलाका नास्ति। नास्ति कूपी अस्ति, किं नास्ति? जलं नास्ति जलं नास्ति जलं नास्ति। अग्निपेटिका अस्ति, किं नास्ति? अग्निशलाका नास्ति। नास्ति अग्निशलाका नास्ति। धनस्यूतः अस्ति, किं नास्ति? धनं नास्ति धनं नास्ति। तालः अस्ति, तालः नास्ति नास्ति। तर्हि अस्ति नास्ति। अस्ति अस्ति किं भवति? नास्ति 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 खलु? तर्हि भवतां गृहे किं किम् अस्ति, किं किं नास्ति? एकैकं वाक्यम्। एकैकं वाक्यं वदतु। एकः एकः अंकिता भगिनी भवती वदतु। मम गृहे कुञ्चिका नास्ति कुञ्चिका नास्ति। अग्निशलाका नास्ति अग्निशलाका नास्ति। वदतु। जलं नास्ति जलं नास्ति। पुनः किं नास्ति? पञ्चवाक्यानि जातानि। स्यूतः नास्ति स्यूतः नास्ति। आम्। इतोपि भवान् भवती वदतु देविका भगिनी। अवगारिका नास्ति। अस्तु। मम गृहे दूरदर्शनं नास्ति। मम गृहे दूरभाषम् अस्ति। दूरभाषा अस्ति। मम गृहे शीतकम् अस्ति। मम गृहे माइक्रोवेव् नास्ति। मम गृहे अग्निपेटिका नास्ति। मम गृहे गैस लाइटर इति अस्ति। गैस लाइटर आम् न भवति। गैस लाइटर तत्तु संस्कृतं न भवति। आलोकवर्तिका तो टॉर्च इति कथ्यते। आलोकवर्तिका अपि न भवति। तस्यापि किमुच्यते? ऊर्जा ज्वालिका एवं किमपि, अथवा ऊर्जा ज्वालिका अथवा तदपि अग्निशलाका इत्यपि वक्तुं शक्यते। अस्तु। शलाका नाम किं भवति? शलाका नाम यत्र दण्डवत् भवति। तर्हि तदपि गैस् लैटर् अपि दण्डवत् भवति खलु? ततः अपि अग्निः आगच्छति। तर्हि तदपि वक्तुं शक्यते। तदपि वक्तुं शक्यते। तदपि अग्निशलाका इति वक्तुं शक्यते। अग्निशलाका अग्निशलाका अस्ति। मम गृहे चतुर्चक्रिका नास्ति। मम गृहे द्विचक्रिका अस्ति। चतुर्चक्रिका न भवति, चतुश्चक्रिका। चतुश्चक्रिका मम गृहे चतुश्चक्रिका
नास्ति, मोटरयानम् चतुश्चक्रिका अस्ति खलु, नास्ति, द्विचक्रिका अस्ति। द्विचक्रिका नाम मोटर्सैकल् अस्ति वा? आम्। तर्हि मोटरयानं भवतु, वदतु। मोटरयानम् अस्ति। द्विचक्रिका इत्युक्ते सैकल् इत्यपि भवति। अस्तु, मोटरयानम् नाम सैकल् अस्ति। मोटरयानम् अस्ति। शोभनं। श्रेया भगिनी भवती वदतु। मम गृहे लेखनी अस्ति, मम गृहे नखरञ्जनी नास्ति। मम गृहे तैलम् अस्ति, मम गृहे नेत्ररञ्जनी नास्ति। मम गृहे तालः अस्ति, मम गृहे मोटरयानं नास्ति। मम गृहे मोटरयानं नास्ति। मम गृहे दर्पणम् अस्ति, मम गृहे पुत्तलिका नास्ति। मम शोभनं। तुहिना वदतु। आं महोदय, मम गृहे तालः अस्ति, मम गृहे तालः अस्ति, मम गृहे कुञ्चिका नास्ति। मम गृहे कृष्णफलकम् अस्ति, मम गृहे सुधाखण्डं नास्ति। मम गृहे व्याजनमस्ति, मम गृहे कृष्णफलकमस्ति, सुधाखण्डः नास्ति। मम गृहे व्याजनमस्ति, मम गृहे दूरदर्शनं नास्ति। मम गृहे पुस्तकमस्ति, मम गृहे स्यूतः नास्ति। मम गृहे दर्पणमस्ति, शोभनं। दर्पणमस्ति, किं नास्ति? मम गृहे दर्पणमस्ति, मम गृहे कङ्कतं नास्ति। दर्पणमस्ति, कङ्कतं नास्ति। शोभनम् अवगतवन्तः? सर्वे अवगतवन्तः खलु? अस्ति नास्ति? आं महोदय, सुधाखण्डनं किमर्थं महोदय? सुधाखण्ड नाम चौक् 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 चौक्। अच्छा। और कृष्ण खलु? कृष्णफलकं नाम ब्लैक बोर्ड। আচ্ছা, অনেক জায়গা দেখবে এখন ব্ল্যাক বোর্ড, এখন বোর্ডটা সবুজ রঙের হয়। ভবতি ন वा? तस्य नाम भवति हरितफलकं। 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 फलकं। पुनः महोदय, चषकः किमर्थं? न शृणोति। महोदय, न श्रूयते। इदानीं श्रूयते? आं महोदय। श्रूयते। शोभनं। तर्हि किमुक्तं? चषकः किमर्थं? चषकः नाम ग्लास। ग्लास। अच्छा, ग्लास। तो कूपी बॉटल और चषकः ग्लास। हाँ, चषकः नाम ग्लास। उत्पीठिका नाम टेबिल। उत्पीठिका। और खाट है ना, खाट। हाँ, उत्पीठिका।
उत्पीठिका ठ ट न ठ उत्पीठिका उत्पी तय कय हर्षईकार ठय दीर्घईकार कयाकार उत्पीठिका पीटिका অনেকে বলে টকার অনেকে বলে কিন্তু টকার নয় ঠকার टकारः नास्ति ठकारः पुनः खाड है खलु खाड तस्य संस्कृतं किम् खाट तस्य संस्कृतं खट्वा खट्वा खट आकार खट्वा কি হয় তাকে কি বলা হয় খাটওয়া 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 এবার এই গরমে আমরা যখন কোথাও বাইরে বেরোই কি নিয়ে বেরোই একটা রুমাল নিয়ে বেরোই তো কুত্রাপি গচ্ছামশ্চেৎ কিম স্বীকৃত্য গচ্ছামः একটা রুমাল নিয়ে বেরোই তো তস্য সংস্কৃতম কিম करवस्त्रम तस्य संस्कृतं किम करवस्त्रम এটা হাতে থাকে তো तस्य नाम किम करवस्त्रम सर्वेषां गृहे अस्ति करवस्त्रम् अस्ति सर्वेषां करवस्त्रम् अस्ति पुनः पूर्वं सर्वेषां गृहे किं भवति स्म टॉर्च लाइट भवति स्म खलु टॉर्च लाइट टॉर्च लाइट तस्य संस्कृतं किम् आलोकवर्तिका न आलोकवर्तिका इत्यपि अस्ति पुनः करदीपः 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 करदीप टॉर्च लाइट हस्ते भवति न वा आम् हस्ते भवति अतः तस्य नाम किं करदीपः करदीपः पुनः यदा वयं प्रातः गृहे उत्तिष्ठामः जननी गृहे किं करोति गृहस्य परिष्करोति खलु झाड़ू दाय तो झाड़ू तस्य संस्कृतं किं सम्मार्जनी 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 दन्तेश मय मय आकार वर्गीजय रेप दन्तेनय दीर्घईकार सम्मार्जनी अवगतवन्तः आं महोदय टॉर्च लाइट करदीपः और आलोकवर्तिका আলোকবর্তিকা সেটা আমার মনে হচ্ছে আলোকবর্তিকা হচ্ছে কি হচ্ছে যেটা স্ট্রিট লাইট হয় না ওগুলো হতে পারে আলোকবর্তিকা আমি একটু দেখে জানাবো হ্যাঁ আলোকবর্তিকার সংস্কৃতি দেখে জানাবো হ্যাঁ পরের ক্লাসে আরো কিছু কিছু শব্দ আছে আসলে এইগুলোর হচ্ছে কি সংস্কৃত ভারতীর ওদের একটা বই আছে তো ওটা আমি একটু দেখে তোমাদেরকে জানাবো কিছু কিছু আছে किन्तु केचन शब्दाः सन्ति न विशिष्टा शब्द एते तु आधुनिकाः शब्दाः खलु एते शब्दाः तु पूर्वं नासन् यथा ग्यास् नूतनम् आगतं पूर्वं तु ग्यास् आसीत् नासीत् खलु नूतनम् आगतम् अतः एतेषां किं नूतनं नाम आविष्कृतं यथा मास्क् पूर्वम् आसीत् शते कश्चित् एकः व्यवहरति स्म तस्य संस्कृतं किं मास्क् इत्यस्य मुखावरणं मुखम् आवरयति न वा आवरति मुखम् आवरति खलु अतः तस्य नाम किं मुखावरणं तस्य नाम अस्ति मुखावरणं
नूतनम् आगतं सर्वं खलु। करुणा इत्यस्य नाम करुणा कीटाणुः, करुणा कीटाणुः। अतः तस्य तेषां नूतनतया नाम आविष्क्रियते। अवगतवन्तः? सर्वे अद्यतनीयं पाठं ज्ञातवन्तः? कुत्रापि क्लेशः नास्ति खलु? न क्लेशः नास्ति। क्लेशः नास्ति। तर्हि मया यद् उक्तं तत्र भवन्तः तत्र भवन्तः किं कुर्वन्तु? ध्यानं ददातु। किं किम् उक्तं? संस्कृत 4 सोपानानि उक्तानि। कानि सोपानानि? श्रवणं पठनं लेखनं सम्भाषणं। अस्तु। अहम् एकवारं इतः परं कृष्णप्रिया भगिन्या सह वार्तालापं कृत्वा सा भगिनी किं किं पाठितवती तत् किञ्चित् श्रुत्वा पुनः तस्य अर्धहोरां यावत् किञ्चित् अभ्यासादिकं कृत्वा नूतनं पाठम् इतः परं वयं पठिष्यामः। কৃষ্ণপ্রিয়া দিদি তোমাদের কি কি পড়িয়েছে আমি একটু ওনার কাছ থেকে জেনে, উনি যেটা পুরনো পড়িয়েছেন পুরনো পড়াটারও তো আমাদের কিছু অভ্যাসের দরকার। তো আমাদের 2 ঘন্টার ক্লাসে ওই পুরনো পাঠকে কিছুটা দেখব, ওটা দেখে নিয়ে আমরা নতুন নতুন কিছু জানার জন্য করার জন্য আমরা চেষ্টা করব। ঠিক আছে? परस्मिन् दिवसे भवन्तः एकामेकां श्रुत्वा ज्ञात्वा आगच्छन्तु। अहं सर्वेभ्यः एकं জ্ঞান। অবগতবন্তः? আমি সকলের থেকে একটি একটি করে গল্প সকল একটু রেডি করে একটু ভেবে আমি বলবো। ঠিক আছে? শ্রীয়তে মহোদয়। न श्रूयते महोदय, ध्वनिः न आगच्छति। हरि ओम्। आम्। हरि ओम्। आम्, अधुना श्रूयते। श्रूयते खलु? अधुना श्रूयते। इतः परं वयं अर्धहोरां यावत् संस्कृतकथां भवन्तः संस्कृतेन किञ्चित् वदिष्यन्ति, अहं श्रोष्यामि। कथा वा भवतु, यत्किमपि विषये भवतु, भवन्तः किञ्चित् किञ्चित् संस्कृतेन वदिष्यन्ति। अवगतवन्तः? अस्तु। अद्यतनीया वर्गः समाप्ते। नमो नमः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे सन्तु भवेत्। ओम शांति शांति। धन्यवाद।